अमावास्या पिशाचाः रङ्गपुरस्य श्रीरङ्गस्य कमलापुरस्य कमलायाः च विवाहः अभवत्। श्रीरङ्गस्य मातापितरौ बाल्ये एव दिवङ्गतौ आस्ताम्। तस्य पोषिका पितामही अपि दिवङ्गता आसीत्। परम्पराप्राप्तां भूमिं कृष्यर्थम् अन्यस्मै दत्तवान् आसीत् श्रीरङ्गः। ततः प्राप्तेन आयेन सः सुखेन दिनानि यापयन् आसीत्। कमलायै नूतनं गार्हस्थ्यजीवनं विशेषतः अरोचत। श्वश्वाः पीडा तु न आसीत् गृहे। पतिः पत्नी च सन्तोषेण कालं यापयन्तौ आस्ताम्। श्रीरङ्गस्य पार्श्वगृहे भाटकार्थं कान्तानामिका काचित् आसीत्। सा एतयोः सन्तोषं निराकन्तजीवनं च न सहते स्म। एतयोर्मध्ये कलहः उत्पादनीयः इति चिन्तयित्वा सा प्रतिदिनं श्रीरङ्गम् अधिकृत्य कमलां पिशुनवचनानि वक्तुम् उद्युक्ता अभवत्। पाकं कर्तुं कष्टम् अनुभवन्तीं कमलां दृष्ट्वा सा वदति स्म, भवत्याः पत्युः उद्योगः कोऽपि नास्ति खलु? किमर्थं तेन पाककरणे भवत्याः साहाय्यं न करणीयम् इति। कार्यं समाप्य उपविष्टवतीं कमलां वदति स्म सा, भवत्याः पतिः विवाहानन्तरम् आभूषणं वस्त्राणि वा न दापितवान्। वस्तुतः भवत्यां तस्य अनुरागः एव नास्ति इति। वस्त्रं प्रक्षालयन्तीं कमलां दृष्ट्वा यदि भवत्याः पतिः वरदक्षिणा दातुं सिद्धः स्यात् तर्हि भवत्या इतोपि उत्तमः पतिः प्राप्तः अभविष्यत् इति वदति स्म। कान्तायाः एतादृशानि वचनानि श्रुत्वा कमला कलुषितमनस्का जाता। प्रतिदिनं विनाकारणं पत्या सह कलहम् आरब्धवती सा। पदे पदे पतिं तिरस्करवचनानि वदति स्म सा। अथ कदाचित् रात्रौ कान्तायाः वचनानि स्मरन्ती कमला निद्राम् एव न प्राप्तवती। किन्तु श्रीरङ्गः तु सशब्दं निद्रां कुर्वन् आसीत्। पत्युः निद्राम् असहमाना कमला श्रीरङ्गम् उत्थाप्य, भवान् घोरिकां स्थगयति उत अहमेव कुत्रापि अन्यत्र गच्छामि इति कोपेन उक्तवती। अर्धरात्रे उत्थाप्य निद्राभङ्गं कृतवतीं पत्नीं दृष्ट्वा कोपेन, अर्धरात्रे भवत्याः गमनं किमर्थम्? अहमेव कुत्रापि गच्छामि इति उक्त्वा गृहात् निर्गतवान् श्रीरङ्गः। पत्न्याः मूर्खतां चिन्तयन् श्रीरङ्गः ग्रामस्य अन्ते विद्यमानम् अरण्यं प्रविष्टवान्। अमावास्यायाः कारणतः समग्रम् अरण्यम् अन्धकारमयम् आसीत्। अन्धकारात् भीतः श्रीरङ्गः यावत् प्रत्यागन्तुम् उद्युक्तः तावता तेन किञ्चित् दूरे विद्यमानस्य वटवृक्षस्य अधः दीपः दृष्टः। सः तं दीपप्रकाशम् अनुसृत्य गतवान्। वटवृक्षस्य अधः चत्वारः पिशाचाः विनोदकार्यक्रमे मग्नाः आसन्। मूर्खपत्न्याः सहवासस्य अपेक्षया एतेषां पिशाचानां सहवासः एव वरम् इति चिन्तयन् श्रीरङ्गः धैर्येण अग्रे गतवान्। तावती काले नायकपिशाचः, सर्वे श्रद्धया शृण्वन्तु, चतुर्णां मध्ये यः सर्वान् हसयति तेन एकम् अपूर्वम् उपायनं प्राप्यते इति उक्तवान्। क्षणाभ्यन्तरे एकः पिशाचः गीतं गीतवान्, अपरः नृत्यं कृतवान्, तृतीयः विनोदकणिकाम् अवदत्। तेषां कार्यक्रमस्य दर्शनात् श्रीरङ्गस्य सन्तोषः न अभवत्। सः तत्रैव वृक्षस्य अधः सुखेन शयनः निद्रां कुर्वन् घोरिकाम् आरब्धवान्।
घोरिकायाः ध्वनिं श्रुत्वा पिशाचाः दिग्भ्रान्ताः सन्तः परितः दृष्टिं प्रसारितवन्तः। वटवृक्षस्य अधः निद्रां कुर्वन्तं श्रीरङ्गं दृष्ट्वा चत्वारः पिशाचाः अपि मन्दं मन्दं श्रीरङ्गस्य समीपम् आगतवन्तः। घोरिकां कुर्वतः श्रीरङ्गस्य उदरम् उपरि अधः च लयबद्धतया सञ्चरति स्म। श्मश्रु अपि विचित्रगत्या कम्पते स्म। एतत् सर्वं दृष्टवतां तेषां पिशाचानां महान् हासः आगतः। पिशाचानां हासं श्रुतवतः श्रीरङ्गस्य जागरणम् अभवत्। तदा पिशाचनायकः वयं प्रत्यमावास्यां विनोदकार्यक्रमम् आयोजयामः। एतस्मिन् दिने भवतः एव जयः। अद्य अस्माकं महान् सन्तोषः अभवत् इत्युक्त्वा एकं कृष्णवर्णीयः शिरस्त्रं तस्मै दत्त्वा अन्यैः सह ततः अदृश्यः अभवत्। तावती काले श्रीरङ्गस्य कोपः न्यूनः जातः आसीत्। सः गृहं प्रति प्रस्थाय प्रातःकाले गृहं प्राप्तवान्। तदा तस्य पत्नी गृहस्य पुरतः रङ्गवल्लीं लिखन्ती आसीत्। पतिं दृष्ट्वा सा तूष्णीं स्थितवती। मम मूर्खतां क्षाम्यतु इति वक्तव्यम् इति चिन्तयन्ती आसीत् सा। शत्रवः स्नेहिताः वा क्षमां याचन्ते चेत् शोभते, परन्तु पतिपत्न्योर्मध्ये क्षमायाचनस्य प्रसक्तिः एव नास्ति इति उक्तवान् श्रीरङ्गः। मम मनसि प्रवर्तमानं चिन्तनं एषः कथं ज्ञातवान् स्यात् इति चिन्तयन्ती कमला आश्चर्यचकिता अभवत्। भवत्याः चिन्तनं कथम् अहं ज्ञातवान् इति मया अपि न ज्ञायते। एतत् मयि अपि आश्चर्यं जनयति इति पत्नीम् उक्तवान् श्रीरङ्गः। शिरसि कृष्णवर्णीयं शिरस्त्रं किमर्थं धृतवान् भवान्? एतत् असमीचीनं दृश्यते इति वदन्तीं पत्नीं दृष्ट्वा श्रीरङ्गः शिरस्त्रं हस्तेन गृहीतवान्। यदा सः शिरस्त्रं निष्कासितवान् तदा पत्न्याः चिन्तनं न ज्ञातवान्। पिशाचाः मह्यम् अपूर्वं शिरस्त्रम् एव दत्तवन्तः इति जानन् श्रीरङ्गः सन्तोषेण अरण्ये प्रवृत्तं समग्रं पत्नीं निवेदितवान्। कमला किञ्चित् कालं चिन्तयित्वा, आर्य, एतत् शिरस्त्रम् अपूर्वम् अस्ति, एतत् नीत्वा महाराजाय ददातु। शत्रवः के, मित्राणि कानि इति ज्ञात्वा सः शान्त्या राज्यभारं निर्वहतु नाम एतत् शिरस्त्रं महाराजस्य विशेषोपयोगाय भविष्यति इति उक्तवती। भद्रे कमले, भवत्यां यावती देशभक्तिः अस्ति तावती भक्तिः प्रत्येकस्मिन् यदि भवति तर्हि राज्ये सुभिक्षा निश्चयेन भविष्यति इति उक्त्वा श्रीरङ्गः तस्मिन् एव क्षणे ततः प्रस्थाय राजधानीं प्राप्तवान्। महाराजेन मिलित्वा अरण्ये प्रवृत्तं समग्रं निवेद्य कृष्णवर्णीयं शिरस्त्रं तस्मै भक्त्या समर्प्य ततः निर्गन्तुम् उद्युक्तः अभवत् सः। तदा महाराजः तम् अवरुध्य, श्रीरङ्ग, भवतः देशभक्तिः श्लाघनीया अस्ति, अतः भवता इतः उपायनम् अस्वीकृत्य न गन्तव्यम् इत्युक्त्वा स्यूतपरिमितानि सुवर्णनाणकानि तस्मै दत्तवान्। गृहम् आगत्य श्रीरङ्गः सुवर्णनाणकानि पत्न्यै दर्शितवान्। कमले, एतत् सर्वं धनं किं कुर्मः इति तां पृष्टवान् च। तदा कमला, आर्य, गृहे धनस्य स्थापनात् किमपि प्रयोजनं नास्ति। भवतः मित्राणि ये वाणिज्यं कुर्वन्ति तेभ्यः वाणिज्यरहस्यं सर्वं ज्ञात्वा भवान् अपि वाणिज्यस्य आरम्भं करोतु। कस्मिंश्चित् कार्ये भवान् मग्नः भवति चेत् भवतः जडित्वम् अपगतं भविष्यति इति उक्तवती। कान्ता अनुजायाः विवाहार्थं गतवती आसीत्।
आगमनानुक्षणं सा श्रीरङ्गस्य वैभोगं दृष्ट्वा निर्मूढा अभवत्। सम्भाषणसमये सा कमलायाः मुखात् पिशाचानां रहस्यं ज्ञातवती। ततः सा रात्रौ पतिं कनकराजम् उद्दिश्य, अद्य अमावास्या, भवान् अरण्यं गत्वा घोरिकया तेषु पिशाचेषु सन्तोषं जनयतु। तदा ते भवते कृष्णवर्णीयं शिरस्त्रं दद्युः। तत् धृतं चेत् अन्येषां मनसि स्थितः विचारः ज्ञातुं शक्येत। किन्तु किं तेन? भवान् तान् अदृश्यतां गन्तुम् उपकारकं शिरस्त्रम् एव प्रार्थयतु। तत्प्राप्य शिरसि धृत्वा अदृश्यतां गत्वा राजधानीं प्राप्य महाराजस्य समग्रं सम्पत्तिम् आनयतु। राज्ञ्याः वज्रमयः कण्ठहारः अपि अविस्मृत्य आनीतव्यः भवतः इति आज्ञास्वरेण उक्तवती। तत् कनकराजः भीत्या, घोरिकां कर्तुम् एव अहं न जानामि खलु इति उक्तवान्। तदा कान्ता, मनुष्यः मनः करोति चेत् यत्किमपि साधयितुं शक्नोति इति किं भवान् विस्मृतवान् इति कोपेन पृष्टवती। कनकराजः अनन्यगतिकया अरण्यं गतवान्। अरण्ये सः पिशाचान् दृष्ट्वा भयेन कम्पमानः सन् उच्चैः आक्रन्दनं कृतवान्। तदा सर्वे पिशाचाः आश्चर्यचकिताः सन्तः तं परितः आगत्य स्थितवन्तः। तेषु कश्चित्, भोः, कः भवान्? अत्र आगत्य अस्माकं विनोदस्य भङ्गः किमर्थं कृतवान् भवान् इति कोपेन पृष्टवान्। कनकराजः इतोपि अधिकां भीतिं प्राप्य कम्पमानस्वरेण, एतत् आक्रन्दनं न, अपि तु घोरिका अस्ति इति उक्तवान्। तस्य उत्तरं श्रुत्वा सर्वे पिशाचाः हसितवन्तः। भवान् कश्चन महाविदूषकः अस्ति। भवतु, भवान् अन्धकारे किमर्थम् एतावद्दूरम् आगतवान् इति पृष्टवन्तः। तदा कनकराजः भीतिवशात् कम्पमानस्वरेण अदृश्यताकारकस्य स्त्रशिरस्य निमित्तम् इति उक्तवान्। स्त्रशिरम् इत्येतत् अपूर्वं पदं श्रुत्वा सर्वे पिशाचाः पुनरपि हसितवन्तः। भवान् जन्मतः एव विदूषकः अस्ति। भवतु, भवान् स्त्रशिरम् इति पदं प्रयुक्तवान् खलु, तस्य कः अर्थः इति पृष्टवान् पिशाचनायकः। तावती काले कनकराजः आत्मनि धैर्यं प्रपूर्य, स्त्रशिरम् इति न, शिरस्त्रम् इति पदं तत् भीतिवशात् तथा उच्चारितं मया। मह्यम् अदृश्यताकारकं शिरस्त्रम् आवश्यकम् इति उक्तवान्। अहो, एषः वा विषयः, स्वीकरोतु तावत् इति उक्त्वा वायौ हस्तं चालयित्वा पिशाचनायकः एकं श्वेतवर्णीयं शिरस्त्रं प्राप्य तत् कनकराजाय दत्तवान्। अनन्तरं, भोः, अमावास्याद्वये यावन् विनोदः अस्माभिः प्राप्येत तावन्तं विनोदम् अद्यैव दत्तवान् अस्ति भवान्। अतः इतः तृतीयामावास्यादिने पुनः आगच्छतु भवान् इत्युक्त्वा अन्यैः पिशाचैः सह ततः अदृश्यः अभवत्। कनकराजः उत्साहेन प्रातःकाले दुर्गं प्रविष्टवान्। शिरस्त्रस्य प्रभावेन रक्षकभटानां पुरतः एव गत्वा सः प्रासादं प्रविष्टवान्। तत्रत्यानि धनकनकादीनि सर्वाणि चोरितवान्। अनन्तरं सः अन्तःपुरं प्रविष्टवान्। तत्र राजा राज्ञी च गाढनिद्रायाम् आस्ताम्। प्रकोष्ठे कोणे महाराजस्य मुकुटं, राज्ञ्याः वज्रमयः कण्ठहारः च आसीत्। कण्ठहारं स्वीकृत्य निर्गन्तुम् उद्युक्तस्य कनकराजस्य मनसि विघोरः उत्पन्नः। पत्न्याः कृते एषः कण्ठहारः नीयते, किन्तु मम कृते किम् इति। मम कृते एतत् मकुटं भवतु इति विचिन्त्य सः
महाराजस्य मुकुटं स्वीकृत्य शिरसि स्थापितवान्। गाम्भीर्येण बहिः आगतवान् च। शिरसि भारवहनस्य अभ्यासः न आसीत् इति कारणतः मुकुटधारणे कनकराजस्य क्लेशः अभवत्। दुर्गात् बहिः गमनसमये शिरसि भारम् असहमानः सः मकुटं हस्तेन गृहीतवान्। तदा रक्षकभटाः तं दृष्ट्वा, भोः, कियत् धार्ष्ट्यं भवतः! महाराजस्य मुकुटमेव चोरयित्वा नयन् अस्ति खलु भवान् इति तर्जयन्तः तं बद्ध्वा महाराजस्य समीपं नीतवन्तः। कनकराजस्य आपादमस्तकं कम्पनम् आरब्धम्। यदा मकुटं निष्कासितं तदा शिरस्त्रम् अपि हस्ते आगतम् अस्ति। स्वदौर्भाग्यं स्मरन् सः शिरः अवनमय्य महाराजस्य पुरतः स्थितवान्। महाराजः तं दृष्ट्वा, एतादृशं दुस्साहसं कर्तुम् एतं प्रेरितवान् कः स्यात् इति ज्ञातुं श्रीरङ्गेन दत्तं शिरस्त्रं धृतवान्। तदा कनकराजं तर्जयन्त्याः कान्तायाः मुखं दृष्टं महाराजेन। तदा महाराजः कनकराजस्य पत्नीम् आनेतुं रक्षकभटान् प्रेषितवान्। भटाः ताम् आनीतवन्तः। महाराजः तां यदा भायितवान् तदा सा स्वदोषम् अङ्गीकृत्य कृतं सर्वं निवेदितवती। इदानीम् एव राज्यात् बहिः गन्तव्यम् इति आदिश्य तौ प्रेषितवान् राजा। प्रवृत्तं सर्वं ज्ञात्वा कमला श्रीरङ्गम् उद्दिश्य, अमावास्यापिशाचैः अस्माकं जीवनं सुखमयं कृतम्। कान्ता सदा भवन्तम् अधिकृत्य पिशुनवचनानि वदति स्म। तेषु अहं विश्वासं करोमि स्म। तेन मम अपि क्लेशः भवति स्म इति उक्तवती। तदा श्रीरङ्गः, शृणोतु भद्रे, अविवेकपिशाचः यावत् अस्माकं मनसि वसति तावत् अन्ये पिशुनवचनैः अस्मासु विकारं जनयितुम् अर्हन्ति एव। अतः आदौ अस्माकं मनसः अस्माभिः अविवेकपिशाचः निष्कासनीयः। ततः वयं सुरक्षिताः भवामः इति पत्नीं बोधितवान्। तदारभ्य कमला सन्तोषेण पत्या सह जीवनं यापितवती। कथा समाप्ता।